नमस्कार मित्राणि, शुभसन्ध्या। अद्य वयं चर्चां कुर्मः व्याकरण अनुवाद पद्धति अर्थात् संस्कृत शिक्षण पद्धतीनां कश्चन अत्यन्त महत्त्वपूर्ण अंशः भवति एव। शिक्षण पद्धति मध्ये ये केऽपि पद्धतयः सन्ति अत्र भवन्तः द्रष्टुमर्हन्ति। प्रत्यक्ष पद्धति, परोक्ष पद्धति, अन्वय पद्धति, पुनश्च आरोह पद्धति, अवरोह पद्धति। एतेषु पद्धतिषु व्याकरण अनुवाद पद्धति कश्चन अन्यतम मुख्य अंशः भवति एव। अतः अद्य वयं व्याकरण अनुवाद पद्धति सम्पर्के ये प्रश्नाः अस्ति तान् आलोचनां कुर्मः। विषयम् अत्र चर्चां न कुर्मः। विषय सम्पर्के स्वतन्त्र वीडियो अस्ति, तत् गत्वा भवन्तः द्रष्टुम् अर्हन्ति। पूर्वं वयं वर्णप्रकरणं पुनश्च परिभाषाप्रकरणविषये चर्चां कृतवन्तः एव। तत्सर्वं भवन्तः यदि न दृष्टवन्तः उपरि ऐ बटन् मध्ये उपलभ्यते, गत्वा द्रष्टुं शक्नुवन्ति एव। यदि अत्र नूतनाः सन्ति अत्र सब्स्क्राइब इत्यादिकं कर्तुम् अर्हन्ति। शिक्षकनियुक्तिसम्पर्के सूचनां प्राप्तुं भवन्तः इन्स्टाग्राम मध्ये अनुकरणं कर्तुम् अर्हन्ति। PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम मध्ये प्रवेष्टुं शक्नुवन्ति एव। तर्हि आरम्भं कुर्मः अचिरात् एव। प्रथमप्रश्नः अस्ति, भाषायाः शुद्धता ज्ञानार्थं डेस् शिक्षायाः अध्ययनम् अपरिहार्यम्। अपरिहार्यम् इत्युक्ते अत्र अपरिहार्यम् इति शब्दस्य अर्थं भवति आवश्यकम् इति, नित्यन्तम् आवश्यकं। भाषायाः शुद्धता ज्ञातुं भवन्तः का शिक्षा इत्युक्ते किं विषयं पठितुं शक्नुवन्ति इति अत्र वदति एव। अतः साहित्यं, व्याकरणं, दर्शनं, ज्योतिषं। यदि वेदाङ्गपुरुषं वयं पश्यामः, वेदाङ्गपुरुषस्य एते त्रयः अंशाः भवन्ति एव। व्याकरणं मुखम् इति उच्यते, तत्र ज्योतिषम् अपि भवति। अतः ज्योतिषं नेत्रम् इति उच्यते, तत् स्मरणे स्थापयन्तु। व्याकरणं मुखम् उच्यते, तत् ज्योतिषं नेत्रम् इति उच्यते। अग्रे पश्यन्तु, भाषायाः शुद्धतानिमित्तं का शिक्षायाः अध्ययनं नित्यन्तम् आवश्यकम् इत्युक्ते व्याकरणं। व्याकरणद्वारा किं भवति, वयं शब्दानाम् उत्पत्तिविषये ज्ञानं प्राप्नुमः, शब्दानाम् उच्चारणविषये ज्ञानं प्राप्नुमः, शब्दानां व्यवहारविषये ज्ञानं प्राप्नुमः। शब्दानाम् उत्पत्ति, व्यवहार पुनश्च शुद्धता, एतेषां यदा ज्ञानं सम्यक् रूपेण प्राप्तं भवति, तदा अस्माकं भाषा सम्पूर्णरूपेण शुद्धा भवति एव। अत्र संशयः एव न भवति। अतः भाषायाः शुद्धता ज्ञानार्थं वयं व्याकरणम् अध्ययनं कर्तुं शक्नुमः एव। यदि वयं व्याकरणम् अध्ययनं कुर्मः तर्हि भाषायाः शुद्धता इत्यादि विषये ज्ञानं प्राप्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति, किं तावत् एतेषु पद्यशिक्षणस्य उद्देश्यम् अस्ति इति वदति। तद् न इति उक्तवान्। एतेषु पद्यशिक्षणस्य उद्देश्यं त्रयः चत्वारः सन्ति। तेषु चतुर्षु पद्यशिक्षणस्य किम् उद्देश्यं भवति? रसानुभूतिप्राप्ति, सर्जनात्मकशक्तेः वर्धनं, शब्दभण्डारस्य वृद्धिकरणम्, अर्थवाधनम्। अस्माकं पद्यशिक्षणस्य उद्देश्यं सर्वदा भवति रसानुभूतिप्राप्तिः इति। पद्ये यद् रसं भवति तद् रसप्राप्तिः एव अस्माकं किं भवति, लक्ष्यं भवति। रस इत्युक्ते फलरस अथवा धातुसम्बन्धी इति न चिन्तयन्तु। अस्माकं संस्कृतसाहित्ये श्लोकेषु ये रसाः भवन्ति, यथा शृङ्गाररसः, वैराग्यरसः, एते रसाः, तेषां रसप्राप्तिः एव अस्माकं किं भवति, वीररस। एतेषां रसानां प्राप्तिः एव अस्माकं मुख्यं लक्ष्यं भवति। शृङ्गाररस, वीररस, एतेषां कथं वयं प्राप्नुमः, रसोत्पादनमेव अस्माकं किं लक्ष्यं भवति एव। सर्जनात्मकशक्तिः पश्यन्तु, पद्ये पठित्वा भवन्तः रचना इत्यादि विषये कर्तुं शक्नुवन्ति। पद्यशिक्षणेन सर्जनात्मक इत्युक्ते रचनाकौशलस्य। यथा पद्यं भवन्तः पठितवन्तः, अनन्तरं पद्यं पठित्वा किं भवन्तः प्रबन्धं लेखितुं शक्नुवन्ति वा? एतेन सहित साक्षात् सम्बन्धः न भवति एव। शब्दभण्डारस्य बुद्धिकरणं, शब्दभण्डारस्य बुद्धिनिमित्तं सर्वत्र भवति एव, किन्तु मुख्यं भवति रसानुभूतिप्राप्तिः इति। यथा शब्दभण्डारस्य वृद्धिनिमित्तं भवन्तः गद्यसाहित्यमपि पठितुम् अर्हन्ति, व्याकरणमपि पठितुम् अर्हन्ति, पद्यमपि पठितुं शक्नुवन्ति, किन्तु मुख्यमत्र किं भवति, पद्यशिक्षणस्य मुख्य उद्देश्यम् इत्युक्ते रसानुभूतिप्राप्तिः एव। अर्थवादनम् इति तु न भवति एव। अतः सम्यक् विकल्पः अत्र भवति रसानुभूतिप्राप्तिः इति। परवर्ती प्रश्नं प्रति गच्छामः। अत्यन्तसरलः प्रश्नः अस्ति एव। अष्टाध्यायी विरचितं भवति। अष्टाध्यायी केन विरचितं भवति? महर्षि व्यासेन, व्यासस्य तु न भवति। महर्षि पतञ्जलिना, पतञ्जलिः कृतिद्वयं भवति, इत्युक्ते वक्तुं शक्नुमः एव। एकं भवति व्याकरणदृष्ट्या महाभाष्यम्, अन्यमेकं भवति योगदर्शनम् इति। यतः एतदपि न भवति। तद्वदपि व्यासस्य अपि किं भवति, 18 पुराणानि, महाभारतं, तत्पुनश्च दर्शनं बहु भवति एव नाम। अतः महर्षि व्यासदेव अपि न भवति अत्र। परवर्ती समये भवति महर्षि पाणिनिना अष्टाध्यायी इत्यस्य रचनाकारः भवति। अष्टाध्यायी ग्रन्थस्य रचनाकारः भवति महर्षि पाणिनि इति। परवर्ती अतः
महर्षि पाणिनिमपि वैदेशिकः अर्थात् पाश्चात्य भाषावैज्ञानिकः दि गॉड ऑफ ग्रामर इत्यपि उक्तवन्तः एव। अनन्तरम् अस्ति महाकवि कालिदास। महाकवि कालिदास विना भवति। कालिदासस्य सप्तकृतयः येषु नाटकत्रयं पुनश्च महाकाव्यद्वयं पुनश्च खण्डकाव्यद्वयं। तद्भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु एव कालिदासस्य प्रसिद्धं खण्डकाव्यं किं भवति पुनश्च प्रसिद्धं नाटकं किम् अस्ति। एतैः उत्तरं भवन्तः इदानीमेव कमेण्ट् बाक्स् मध्ये लिखन्तु। पश्यामः कति जनानाम् उत्तरं शुद्धं भवति इति। अग्रे पश्यामः। एतत् तु ज्ञातवन्तः एव। अष्टाध्यायी इत्यस्य रचनाकारः भवति महर्षि पाणिनि इति। पतञ्जलि भवति एव महाभाष्यकारः एव। परवर्ती समये पश्यन्तु। भाषाप्रयोगदृष्ट्या व्याकरणं कतिविधं। कश्चन अत्यन्तं महत्त्वपूर्णम् अस्ति एव। भाषाप्रयोगदृष्ट्या व्याकरणं कतिविधम् इति प्रश्नं करोति। द्विविधं, चतुर्विधं, त्रिविधं, पञ्चविधम्। अत्र सम्यक् उत्तरं भवति। भाषाप्रयोगदृष्ट्या अस्माकं व्याकरणं किं भवति, द्विविधं भवति। एकं भवति अस्माकं तात्विकव्याकरणं, स्मरणे स्थापयन्तु एतत्। एकं भवति तात्विकव्याकरणम्, अपरम् एकं किम् अस्ति तद् भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु एव। भाषाप्रयोगदृष्ट्या व्याकरणं द्विविधं भवति। एकम् अस्ति तात्विकव्याकरणं, द्वितीयं किम् अस्ति तद् भवन्तः कमेण्ट् बाक्स् मध्ये सूचयन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। यत्र सूत्राणां विश्लेषणं, नियमानाम् अनुशीलनं, संज्ञायाः विचारः, तेषां व्यवहार उपयोगी वर्णनं क्रियते तद् व्याकरणं डेस् इति उच्यते। यत्र नाम यस्मिन् यथा अहम् उक्तवान् पूर्वमेव व्याकरणम् अस्माकं किं भवति, द्विविधम् अस्ति। एकस्मिन् व्याकरणे किं भवति, प्रारम्भिकसमये सूत्राणां विश्लेषणं चलति, पुनश्च तत्र ये नियमाः सन्ति तेषां नियमानाम् अनुशीलनं चलति, संज्ञायाः विचारः भवति, अनन्तरं तेषां किं भवति, व्यवहारः भवति। एतत् सर्वं यत् चलति तत् किम् इति उच्यते, व्यावहारिकं, तात्विकं, मनोतात्विकं, वैचारिकः। पश्यामः चेत् तत्र समीचीनविकल्पः भवति। एतादृशं व्याकरणं तात्विकव्याकरणम् इति उच्यते। अत्र तत्र किं किम् अस्ति तस्य किम् अंशान्ते पश्यन्ति, अतः एतद् व्याकरणं किम् इति उच्यते, तात्विकव्याकरणम् इति उच्यते एव। अग्रे पश्यामः। परवर्ती प्रश्नं, षष्ठप्रश्नः। व्यावहारिकव्याकरणस्य अन्यनाम किम् अस्ति। बहुवारम् एतदपि प्रश्नमपि परीक्षासु अपि पृच्छन् भवति। भवन्तः वक्तुं शक्नुवन्ति व्यावहारिकव्याकरणस्य अन्यनाम किम् अस्ति। तात्विकव्याकरणं, वैचारिकव्याकरणं, छद्मव्याकरणं, पाणिनिव्याकरणं। पश्यामः चेत् तत्र समीचीनविकल्पः भवति। व्यावहारिकव्याकरणम् उच्यते अस्माकं छद्मव्याकरणम् इति। अत्यन्तं सरलः प्रश्नः, एतत् स्मरणे स्थापयन्तु। बहुवारं परीक्षासु आगच्छति एव। व्यावहारिकव्याकरणस्य अन्यनाम किम् अस्ति अथवा छद्मव्याकरणं किम् इति उच्यते। अतः अत्र समीचीनविकल्पः किं भवति, छद्मव्याकरणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। किं तावत् व्याकरणशिक्षादानस्य न उद्देश्यम्। अत्र सामान्यरूपेण पश्यन्ति चेत् किम् एतत् किं तावत् इति एकवारं त्यजामः एव। किं तावत् कदाचित् कन्फ्यूस् कारयति। व्याकरणशिक्षादानस्य उद्देश्यं नास्ति इति प्रश्नं करोति एव। भाषायाः ध्वनितत्त्वविषये परिचयप्रदानम् इत्युक्ते यत्र भवन्तः द्रष्टुं शक्नुवन्ति, विकल्पान् एव भवन्तः द्रष्टुं शक्नुवन्ति एव। तत्र सम्यक् विकल्पः किं भवति तदैव भवन्तः वक्तुं शक्नुवन्ति। ध्वनितत्त्वे द्वारा किं भवति, भाषायाः उच्चारणज्ञानं भवति। अतः अयं विकल्पः न भवति, यतो व्याकरणशिक्षादानस्य उद्देश्यम् एतत् अस्ति। अतः अयं विकल्पः अशुद्धम् अस्ति। वर्णानाम् उच्चारणकौशलप्रशिक्षणम्, उच्चारणकौशलमपि व्याकरणे आवश्यकं भवति, अतः एतदपि अशुद्धम् अस्ति। शब्दानां विभिन्नरूपाणां परिचयप्रदानं, शब्दरूपाणां पुनश्च अन्यधातुरूपाणां परिचयप्राप्तिः भवति, अतः एतदपि अशुद्धम् अस्ति। शुद्धं किं भवति, तर्हि अन्तिमविकल्पः एव। साहित्यस्य उन्नतीकरणं, व्याकरणेन सह साहित्यस्य सम्बन्धः एव नास्ति। नाम कश्चन व्याकरणं पठति चेत् अस्माकं व्याकरणशिक्षादानस्य लक्ष्यं किम् अस्ति, साहित्यस्य उन्नति लक्ष्यं भवति। शब्दानाम् उच्चारणं भवतु, ध्वनीनाम् उच्चारणम्, एतत् सर्वम् आवश्यकं भवति। व्याकरणशिक्षादानस्य उद्देश्यं साहित्येन सह न भवति। यथा वयं साहित्यं पाठयामः चेत् तत्र शब्दानाम् उत्पत्तिविषये न पाठयामः, तथैव व्याकरणशिक्षादानं साहित्यस्य उन्नतीकरणेन सम्बन्धितं न भवति एव। कश्चन छात्रः उत्तमरूपेण शब्दान् लिखतु न लिखतु, अथवा शब्दान् इत्युक्ते साहित्यसम्पर्क्य उत्तमान् शब्दान् व्यवहरतु न करोतु, तेन सह व्याकरणस्य सम्पर्कः एव न भवति एव। अतः सम्यक् विकल्पः भवति चतुर्थविकल्पः एव। परवर्ती प्रश्नः अस्ति व्याकरणशिक्षादानप्रणाली। किं तावत् न व्याकरणशिक्षादानप्रणाली, अर्थात् एतेषु कः भवति, अस्माकं व्याकरणशिक्षादानप्रणाली मध्ये न आगच्छति। पारम्परिकप्रणाली, अवरोहप्रणाली, सरलपाठनप्रणाली, पाठ्यपुस्तकप्रणाली, चत्वारः प्रणाल्यः सन्ति। एतेषां विषये अपि पूर्वं मया चर्चा कृता आसीत् एव, भवन्तः अपि अत्र द्रष्टुम् अर्हन्ति। व्याकरणशिक्षादानस्य एतेषु कः प्रणाली न भवति। यथा पश्यन्तु,
पारम्परिकप्रणाली मध्ये किम् आसीत् सम्पूर्णसूत्राणां रटनम् आसीत् एव। पारम्परिकशिक्षादान मध्ये अपि व्याकरणशिक्षणं भवति एव। यथा गुरुकुलेषु किं भवति, महाभाष्यस्य सम्पूर्णं ते मुखस्थं कुर्वन्ति अथवा अष्टाध्यायी इति ग्रन्थस्य मुखस्थं कुर्वन्ति। अतः पारम्परिकप्रणाली मध्ये किं भवति, अस्माकं व्याकरणस्य पठनं पाठनं प्रचलति एव। अतः प्रथमविकल्पः अशुद्धं भवति एव। परवर्ती विकल्प किं भवति न अवरोह प्रणाली। अवरोह प्रणाली तु भवन्तः अवगच्छन्ति। अवरोह प्रणाली द्वारा तु व्याकरणं पाठनं भवति एव। तत्र प्रारम्भिकसमये एव किं भवति, सूत्रम् आगच्छति, अन्तिमे एव तत्र किं सूत्रम् आगच्छति, अन्तिमे एव उदाहरणम् आगच्छति, प्रारम्भिकसमये सूत्रम् आगच्छति। अतः अत्र सम्यक् विकल्पः किं भवति, सरलपाठनप्रणाली इति। एतेषु चतुर्षु विकल्पेषु अन्तिमविकल्प नाम तृतीयविकल्पः अस्ति सरलपाठनप्रणाली इति। पाठ्यपुस्तकप्रणाली यथा नाम अस्माकं विद्यालयेषु अस्ति, पाठ्यपुस्तके यावत् विषयाः सन्ति तावत् विषयान् एव शिक्षकः तत्र पाठयति, तावदेव अंशान् सः तत्र छात्रान् बोधयति। अतः पाठ्यपुस्तकप्रणाली व्याकरणशिक्षादानस्य काचित् एका प्रणाली इति वक्तुं शक्नुमः एव। अतः पारम्परिकप्रणालीद्वारा अपि शिक्षादानं प्रचलति, अवरोहप्रणालीद्वारा अपि व्याकरणशिक्षादानं प्रचलति, पाठ्यपुस्तकद्वारा अपि प्रचलति एव। तथैव अन्य का प्रणाली अस्ति, यया प्रणाल्या विद्यालये छात्रान् व्याकरणं वयं पाठयामः, तद् भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु एव। परवर्ती प्रश्नः अस्ति, कस्यां प्रणाल्यां विद्यार्थिनः व्याकरणशास्त्रस्य सूत्राणां केवलं कण्ठस्थं कुर्वन्ति, सा का प्रणाली भवति। यस्यां प्रणाल्यां विद्यार्थिनः किं कुर्वन्ति, व्याकरणशास्त्रस्य सूत्राणां केवलं कण्ठस्थं कुर्वन्ति, सा का प्रणाली उच्यते। पारम्परिकप्रणाली, पाठ्यपुस्तकप्रणाली, आरोहप्रणाली, अवरोहप्रणाली। यया पद्धत्या छात्राणां केवलं सूत्राणां कण्ठस्थीकरणं भवति। कण्ठस्थीकरणप्रणाली का अस्ति इति प्रश्नं करोति एव सामान्यरूपेण। ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। कण्ठस्थीकरणस्य परम्परा अस्माकं पारम्परिकप्रणालीषु एव आसीत्। पारम्परिकक्षेत्रे सूत्राणां कण्ठस्थीकरणं केन सम्पर्कितं भवति इत्युक्ते तत्र सूत्राणां कण्ठस्थीकरणम् अस्माकं सम्बन्धित साक्षात् भवति पारम्परिकप्रणाली। पारम्परिकप्रणाली मध्ये किं भवति स्म, तत्र यः शिक्षकः आसीत् सः छात्रान् वदन् आसीत्, भवान् अष्टाध्यायी इत्यस्य प्रारम्भिकसमये कण्ठस्थीकरणं करोतु इति। इदानीमपि चलति, गुरुकुलेषु यदि भवन्तः प्रविशन्ति तत्र गुरुकुलेषु एव कण्ठस्थीकरणप्रणाली अथवा पारम्परिकप्रणाली इदानीमपि प्रचलति एव। तत्र प्रारम्भिकसमये यः छात्रः अस्ति सः अष्टाध्यायी इत्यस्य आरम्भम् अयूनतः आरम्भं करोति एव, सः रटनं करोति, सम्पूर्ण अष्टाध्यायी इत्यस्य सम्पूर्ण रटनं करोति। सा प्रणाली किम् उच्यते, पारम्परिकप्रणाली इति उच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। यस्यां प्रणाल्यां शिक्षकः व्याकरणपुस्तकम् आधारीकृत्य छात्रान् पाठयन्ति, सा का प्रणाली। अत्यन्त सरलः प्रश्नः एव अस्ति। पश्यन्तु, पुस्तकम् आधारीकृत्य, अतः एतत् केन सह सम्पर्कितः अस्ति, पाठ्यपुस्तकप्रणाली। तत्र पाठ्यपुस्तके अस्माकं यावत् विषयाः तत्र उल्लिखिताः भवन्ति तावदेव सः किं करोति, शिक्षकः तत्र पाठयति एव। अर्थात् यदि पाठ्यपुस्तके यदि सन्धिसम्पर्कः अस्ति तत्र सन्धिसम्बन्धी एव सः पाठयति, ततोधिकं न पाठयति। यथा इदानीन्तन एव यानि अस्माकं संस्कृतपुस्तकानि सन्ति तद् भवन्तः अनुकरणं कर्तुम् अर्हन्ति। पाठ्यपुस्तके यावत् भवति शिक्षकः तावदेव पाठयति, पाठ्यपुस्तकम् आधारीकृत्य एव सः पाठयति। अतः सा प्रणाली उच्यते पाठ्यपुस्तकप्रणाली इति। परवर्ती अस्ति, यस्यां प्रणाल्यां शिक्षकः प्राक् कति उदाहरणानि प्रदाय परिशेषे व्याकरणनियमस्य संज्ञां निरूपणं करोति, सा का प्रणाली। अर्थात् प्रारम्भिकसमये उदाहरणं वदति, अन्तिमे व्याकरणनियमम् अथवा संज्ञां निरूपणं करोति, सा का पद्धतिः भवति। आरोह अवरोह पद्धति, परियोजना प्रणाली, आरोह प्रणाली, पारम्परिक प्रणाली। पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवति, अत्र समीचीनम् उत्तरं भवति एव आरोह प्रणाली इति। यस्यां पद्धत्यां शिक्षकः प्रारम्भिकसमये उदाहरणं वदति, अनन्तरं व्याकरणनियमं प्रति गच्छति, संज्ञां प्रति गच्छति। अर्थात् अस्यां नाम अनया पद्धतिद्वारा अहमपि पाठितवान्, अत्यन्तं सरलः भवति एव, अत्र संज्ञा न वक्तव्यमेव। यदि भवन्तः अग्रिमे दिवसेषु संस्कृतशिक्षकः भवन्ति तर्हि भवन्तः तत्र अनुकरणं कर्तुम् अर्हन्ति। अहम् एतद् विद्यालयस्तरे दृष्टवान् स्वयमपि। विद्यालयस्तरे यदा छात्राणां पाठितवान् तदा प्रारम्भिकसमये प्रकृतिप्रत्ययविध अर्थात् कृदन्त पाठयनासम् अहं प्रारम्भिकसमये उदाहरणानि एव दत्तवान् एव। उदाहरणप्रदानात् परमेव उक्तवान् एव अत्र किं भवेत् नियमः, स छात्रः स्वयं वदति अत्र एवम् एवं भवति इति। अतः अत्यन्त उपयोगी प्रणाली भवति, मनोवैज्ञानिकी प्रणाली भवति, यत्र प्रारम्भिकसमये उदाहरणम् आगच्छति, अनन्तरं किं भवति, नियमं प्रति गच्छामः एव। परवर्ती अस्ति, यस्यां प्रणाल्यां शिक्षकः प्राक् संज्ञां प्रदाय परं
उदाहरणमाध्यमेन अधिकं परिशीलनं कुर्वन्ति सा का प्रणाली? आरोह प्रणाली, अवरोह प्रणाली, परियोजना प्रणाली, पाठ्यपुस्तक प्रणाली। अर्थ अत्र सम्यक् विकल्प किं भवति? अपरोह इति भवति। अपरोह प्रणाल्यां प्रारम्भिकसमये किं भवति? तत्र संज्ञाम् आगच्छति, अनन्तरं तत्र नियमं प्रति उदाहरणं प्रति गच्छति। अहम् एतदपि दृष्टवान्। अस्यां पद्धत्यां किं भवति? प्रारम्भिकसमये यः शिक्षकः भवति सः संज्ञां वदति। अहमपि दृष्टवान् एव। प्रारम्भिकसमये संज्ञां बोधयामि, अनन्तरम् उदाहरणं बोधयामि। किन्तु विद्यालयस्तरे किं भवति? यदा संज्ञां बोधयामः छात्रः स्वयम् उदाहरणस्य निर्माणं कर्तुं तथा सः सक्रियः न भवति, तथा सः सक्षमपि न भवति, तावत् तस्य बुद्धिः अपि न आगच्छति। अतः उदाहरणानि अपि एकं द्वे तत्र पुरतः अपि तस्य स्थापनीयं भवति। किन्तु आरोह प्रणाली द्वारा उदाहरणम् एकं द्वयं वदति चेत् सः स्वयम् उदाहरणं वदति, सः कीदृशपि छात्रः भवतु। अस्तु, अत्र सम्यक् विकल्पः किम् अस्ति? अवरोह प्रणाली इति अस्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। 13 प्रश्नः अस्ति। यस्यां प्रणाल्यां प्राक् सैद्धान्तिकज्ञानविषये अवगतं कारयित्वा पश्चात् तस्य सैद्धान्तिकस्य संगति व्यवहारिकता च प्रयोग शालायां परीक्षा क्रियते, सा का पद्धतिः अस्ति? 13 प्रश्नः भवति। अत्र पश्यामः चेत् सम्यक् विकल्पः अस्ति। एतद् भवति ह्यूरिस्टिक् प्रणाली। अतः सम्यक् विकल्पः किं भवति? ह्यूरिस्टिक् प्रणाली। यत्र परीक्षा सम्पर्कीय विषय आगच्छति, परीक्षण सम्पर्कीय विषय आगच्छन्ति, तत्र ह्यूरिस्टिक् प्रणाली भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। यस्यां प्रणाल्यां शिक्षकः व्याकरणशास्त्रस्य नियमावली, सूत्रावली, कौशलविषये व्याख्यां क्रियते। यत्र शिक्षकः किं करोति? व्याकरणशास्त्रस्य नियमावली, सूत्रावली, कौशल इत्यादि विषये व्याख्यां करोति, सा का प्रणाली अस्ति? ह्यूरिस्टिक्, आरोह, भाषा संसर्ग, पुनश्च परियोजना। अत्र किं भवितुमर्हति? भवन्तः वक्तुं शक्नुवन्ति एव। शिक्षकः किं करोति? व्याकरणशास्त्रस्य नियमावली, सूत्रावली, कौशल इत्यादि विषये व्याख्यां करोति, सा भवति परियोजना प्रणाली। एतत् परियोजना प्रणाली, ह्यूरिस्टिक् प्रणाली, एतेषां वीडियो न अभवत्। एकवारम् एतेषां वीडियो अपि शीघ्रमेव निर्माणं कुर्मः, तत्र भवन्तः ज्ञास्यन्ति परियोजना प्रणाली इत्युक्ते का भवति इति। अस्तु, परवर्ती प्रश्नः अस्ति। 15 प्रश्नः। यस्यां प्रणाल्यां विद्यार्थिनः मनोवैज्ञानिक आधारीकृत्य भाषायाः व्यवहारज्ञानविषये यत्नशीला भवन्ति, सा का प्रणाली अस्ति? यस्यां प्रणाल्यां विद्यार्थिनः किं भवन्ति? मनोवैज्ञानिक आधारीकृत्य भवन्ति। मनोवैज्ञानिक सम्पर्कीय यदि प्रश्नः आगच्छति चेत् किं भवति तत्र? पुनश्च इतोपि किं तत्र वदति? मनोविज्ञान आधारीकृत्य भाषायाः व्यवहारिकज्ञानविषये अपि प्रयत्नशीलः भवति, सा का प्रणाली अस्ति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् अत्रापि तद्वदेव 4 विकल्पाः सन्ति। ह्यूरिस्टिक् प्रणाली, पुनश्च परवर्ती समये अस्ति किं? भाषा संसर्ग प्रणाली, पुनश्च प्रणाली, आरोह प्रणाली। अत्र पश्यामः चेत् सम्यक् विकल्पः किं भवति? अत्र वयं किं भवति? मनोविज्ञानिकगुणान् पश्यामः, पुनश्च तद् आधारीकृत्य भाषायाः व्यवहारिकज्ञानविषये अपि वयं प्रयत्नं कुर्मः। एतत् स्मरन्तु, मनोविज्ञान अस्ति इति कारणात् आरोह प्रणाली इति बहूनाम् अपि किं भवति? मतं भवति। किन्तु आरोह प्रणाली मध्ये व्यवहारिकज्ञानं प्राप्तं न भवति। व्यवहारिकज्ञानं कुतः प्राप्यते इत्युक्ते ह्यूरिस्टिक् प्रणालीतः व्यवहारिकज्ञानं प्राप्नुमः वयम्। अतः सम्यक् विकल्पः अत्र किं भवति? ह्यूरिस्टिक् प्रणाली इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। साधारणतः विद्यालये व्याकरणशास्त्रस्य पाठनसमये कति प्रणाल्यः व्यवह्रियन्ते? एतादृशम् एकं प्रश्नमस्ति। प्राक्टिकल रूपेण यदि एतत् पश्यामः तर्हि एतस्य उत्तरं कदाचित् भिन्नं भवितुमर्हति। विद्यालयेषु इदानीं किं भवति? प्रणाली, एका प्रणाली अथवा प्रणाली द्वयमेव प्रचलति। यथा पश्यन्तु, अस्माकं किं भवति? बहुषु विद्यालयेषु अहं बहुत्र दृष्टवान् अवरोह प्रणालीद्वारा पाठयन्ति। पुस्तकानि अपि तद्वदेव निर्मितानि सन्ति। अतः अवरोह प्रणाली, पुनश्च केषुचित् स्थानेषु आरोह प्रणाली, नैकेषु स्थानेषु पाठ्यपुस्तकप्रणालीद्वारा शिक्षादानं प्रचलति एव। किन्तु अत्र वैयक्तिकदृष्ट्या वयं पश्यामः चेत् कति प्रणाल्यः प्रचलन्ति एव। नियमदृष्ट्या पश्यामः चेत् 3, 4, 5, 6। अहं तु त्रयाणां प्रयोगविषये अहं साक्षात् उदाहरणरूपेण स्थापितवान् एव, आरोह अवरोह पाठ्यपुस्तकः। किन्तु वास्तविकरूपेण इतोपि एका प्रणाली भवति, सा भवति ह्यूरिस्टिक् प्रणाली। अतः 4 प्रणाल्यः एव विद्यालयेषु प्रचलन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। साधारणतः विद्यालये व्याकरणशास्त्रस्य पाठनसमये प्रणाल्यः व्यवहारं क्रियन्ते। आरोह, अवरोह, परियोजना, ह्यूरिस्टिक्। पुनश्च पाठ्यपुस्तक, आरोह, अवरोह, भाषा संसर्ग। आरोह प्रणाली
परियोजना प्रणाली, भाषा संसर्ग प्रणाली, पारंपरिक परियोजना आरोह। पश्यामः चेत् अत्र समीचीनविकल्पः किं भवति? विद्यालयेषु पाठनक्षेत्रे चतस्रप्रणाल्यः प्रचलन्ति, आरोह अवरोह परियोजना ह्यूरिस्टिक्। केषुचित् स्थानेषु परियोजना इति भवति, केषुचित् स्थानेषु पाठ्यपुस्तकप्रणाली इति भवति। परवर्ती प्रश्नं प्रति गच्छामः। ए बुक् आफ् संस्कृत इति पुस्तकं केन विरचितम्? एतत् पुस्तकस्य सम्पूर्ण नाम अपि अस्ति ए बुक् आफ् संस्कृत इति न भवति। चत्वारि विकल्पाः सन्ति। डॉक्टर वैद्यनाथ मिश्र भास्करेण, डॉक्टर उदयशंकर झा महोदयेन, मैक्समुलर अथवा रामकृष्ण गोपाल भंडारकर महोदय। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? डॉक्टर रामकृष्ण गोपाल भंडारकर महोदय एव एतस्य पुस्तकस्य रचनाकारः भवति। परवर्ती समये एव किं भवति? तस्य शिष्याः अपि एतस्य पुस्तकस्य अपि अनुकरणं कुर्वन्ति। यतः परं सम्पूर्ण भारतवर्षे अस्माकं मेकल् शिक्षायाः आरम्भः भवति। इत्युक्ते मेकल् शिक्षा या अस्ति तस्य भारते यदि कश्चन प्रवेशं कारयति तर्हि सः भवति अयं महोदय एव। ततः पूर्वम् अनुवादपद्धतिः अस्माकं शिक्षाप्रणाली मध्ये न आसीत्, किन्तु डॉक्टर रामकृष्ण गोपाल भंडारकरः यदा एतत् पुस्तकं प्रकाशितवान्, एतत् प्रणाल्याः अपि व्यवहारं कर्तुं स इष्टवान् एव, तस्मिन् समये भारते किं भवति? आङ्ग्लशिक्षायाः प्रचलनम् अधिकं भवति। अस्तु, ए बुक् आफ् संस्कृत इति पुस्तकस्य रचनाकारः भवति एव डॉक्टर रामकृष्ण गोपाल भंडारकर महोदय एव। परवर्ती अस्ति डॉक्टर भंडारकरस्य मतेन अनुवाद पद्धति कतिविधा? भंडारकरस्य मतानुसारम् अनुवाद पद्धति कतिविधा भवन्ति? द्विविधा, त्रिविधा, चतुर्विधा, पञ्चधा। पश्यामः चेत् अत्र समीचीनविकल्पः किं भवति? डॉक्टर भंडारकर महोदयस्य मतानुसारम् अस्माकं अनुवाद अर्थात् व्याकरण अनुवाद पद्धति चतुर्विधा भवति। ताः चतस्रः पद्धत्यः काः सन्ति? भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु एव। यतोहि पूर्वम् एतस्मिन् विषयं विशेषरूपेण चर्चां कृतवान् आसीत्, अतः भवन्तः तद् कमेण्ट् बाक्स् मध्ये वदन्तु। चतस्र प्रणाली का प्रणाली सन्ति एव। परवर्ती प्रश्नः अस्ति, अनुवादविधि केन प्रचलिता आसीत्? अनुवादविधि इत्युक्ते व्याकरण अनुवादविधि समग्र भारतवर्षे केन प्रचलिता आसीत्? मैक्समुलर महोदय, डॉक्टर उदयशंकर झा महोदय, बाल गंगाधर तिलक महोदय अथवा भंडारकर महोदय। अहम् उक्तवान् एव भंडारकर महोदयस्य एव प्रभावद्वारा एव डॉक्टर रामकृष्ण भंडारकर महोदय तस्य एव प्रभावद्वारा किं भवति? सम्पूर्ण भारतवर्षे एव किम् अनुवादपद्धतिः प्रचलति एव। अतः सम्यक् विकल्पः अत्र भवति भंडारकर महोदयः। क्षणमेकं, भंडारकर महोदय इति एव किं भवति? अस्माकं शुद्धम् उत्तरमेव भवति एव। कदाचित् प्रश्नः अपि आगच्छति एव, तस्य सम्पूर्ण नाम किम् अस्ति इति। अतः तत्र सम्पूर्ण नाम भवति रामकृष्ण गोपाल भंडारकरः इति। परवर्ती प्रश्नः अस्ति, डॉक्टर भंडारकरस्य मतेन अनुवादपद्धतिः मुख्यतः चतुर्विधा भवति, यथा व्याकरण आधारित पाठम्, अभ्यासं, संस्कृतात् मातृभाषया अनुवादं, मातृभाषया संस्कृतेन अनुवादं। परवर्ती विकल्पाः सन्ति, पश्यन्तु। अनुवादम्, अभ्यासं, व्याकरण पाठनं, व्याकरण आधारित पठनम्। अनुवादम्, अभ्यासं, व्याकरण पठनं, व्याकरण आधारित पठनं, मातृभाषया अनुवादं, संस्कृतेन अनुवाद प्रबन्ध। पश्यामः चेत् चतस्र पद्धतयः भवन्ति अस्माकं व्याकरण आधारित पाठनं, पुनश्च अभ्यासं, संस्कृतात् मातृभाषां प्रति अनुवाद, पुनश्च मातृभाषातः संस्कृतेन अनुवाद। एवं प्रकारेण चतस्रः पद्धत्यः एव किं भवति? अस्माकं भंडारकरस्य मतानुसारं भवन्ति। बहुवारं प्रश्नम् आगच्छति एव, तत् स्मरणे स्थापयन्तु। अतः अहमपि पृष्टवान् प्रश्ने एव, भंडारकरस्य काः चतस्र पद्धतयः सन्ति? चतस्र पद्धतयः भवन्ति व्याकरण आधारित पठनम्, अभ्यासं, संस्कृतात् मातृभाषा अनुवाद, मातृभाषातः संस्कृतेन अनुवाद इति चतस्र पद्धतयः भवन्ति। परवर्ती प्रश्नं प्रति गच्छामः। अनुवादकार्यं केन सम्पादितं भवति? अनुवादकार्यं केन सम्बन्धितं भवति इति कदाचित् अहं चिन्तयामि। अनुवादकार्यं केन सम्पादितम् इति स्थाने कदाचित् सम्बन्धितम् इति भवति। सम्पादितम् इति न भवति, सम्बन्धितं भवति। अनुवादकार्यं केन सह सम्बन्धितं भवति इत्युक्ते व्याकरणभित्तिकृत्य, अर्थात् व्याकरणेन सह सम्बन्धितं भवति, अथवा व्याकरण संबंधित अथवा व्याकरण पठनेन सह एव व्याकरण किं भवति? अस्माकम् अनुवादकार्यं सर्वदा संश्लिष्ट भवति। गद्य पद्ये इत्यादि क्षेत्रे अनुवादविषये यथा न पृच्छति तथा व्याकरणस्य अंशः एव भवति एव। परवर्ती प्रश्नः अस्ति, क्रियान्वितं किम्? अत्र सम्यक् विकल्पः अस्ति क्रियान्वितं कारकम् इति। एतत् स्मरणे स्थापयन्तु। क्रियान्वितं किम्? क्रियान्वितम् इत्युक्ते भवति क्रियान्वितं कारकम् इति। एतदपि स्मरणे स्थापनीयम्। अतः एव अहं परिभाषाप्रकरणं पाठितवान् आसीत्, यतोहि परिभाषाप्रकरणे एते अंशाः सन्ति एव। तद्वदेव समास इत्युक्ते किम्?
तदपि मया उक्तमासीत् एव परिभाषाप्रकरणे समासविषये तत्र अस्माकं शास्त्रेषु किं लिखितमस्ति प्रत्यय इत्युक्ते किम् एतदपि मया उक्तमेव आसीत्। यथा वयं जानीमः एव यथा क्रियान्वितं कारकं भवति तथैव किं भवति प्रत्ययसम्पर्के किम् उल्लिखितं भवति प्रत्ययसम्पर्के तत्र उल्लिखितं भवति प्रत्ययः परश्च एवं प्रकारेण तत्र भवति एव। तथा एतत् सर्वं सामान्यरूपेण अस्माकं स्मरणे स्थापनीयमेव यतोहि कदाचित् परीक्षासु आगच्छति एव। भाषासाहित्यम् आधारितं भवति। भाषासाहित्यम् अस्माकं केन सह आधारितं अथवा केन सह सम्पर्कितं भवति एव। भाषासाहित्यं तर्कशास्त्रं संस्कृतं प्राकृतं व्याकरणशास्त्रं। भाषासाहित्यम् अस्माकं सम्बन्धितं भवति व्याकरणशास्त्रेण सह एव। अतः सम्यक् विकल्पत्र किं भवति भाषासाहित्यं व्याकरणेन सह एव सम्बन्धितं भवति अथवा व्याकरणसाहित्यस्य आधारं भवति। आधारम् इत्युक्ते माध्यमः अवगच्छन्ति किल तस्य अंशः इति वक्तुं शक्नुमः। भाषासाहित्यं कस्य अंशः अस्ति इत्युक्ते भाषासाहित्यम् अस्माकम् अंशः भवति व्याकरणशास्त्रस्य कश्चन अंशः अस्ति एव। तत्र भाषाणाम् उत्पत्ति भाषाणाम् उच्चारण भाषाणां व्यवहारीकरणम् इत्यादि विषये वयं जानीमः एव। परवर्ती प्रश्नं प्रति गच्छामः। अनुवादकार्ये अनवरत व्याकरणस्य अभ्यासकृते भाषासाहित्य टेस्ट् दृश्यते। शुद्धता सरलता माधुर्यं सुन्दरम्। अनुवादकार्ये अनवरत व्याकरणस्य अभ्यासकृते भाषासाहित्ये सुन्दरं दृश्यते। भाषासाहित्यम् अत्यधिकं सुन्दरं भवति सुरुष्टं भवति। अतः सम्यक् विकल्प चतुर्थ विकल्प एव अत्र भवति। परवर्ती प्रश्नं प्रति गच्छामः। 26 प्रश्नः अस्ति कः तावत् अनुवादपद्धत्या न गुणः अर्थात् अनुवादपद्धति इत्युक्ते व्याकरण अनुवादपद्धति अथवा भण्डारकर पद्धति तस्याः गुणः नास्ति इति पद्धतिः एव। एतया पद्धत्या विद्यार्थिनः शिक्षकगणाः च सृजनशक्त्या वृद्धिः भवति। विद्यार्थिनां स्वयं सुप्रङ्क्ति हेतु श्रेणीप्रकोष्ठ सकारात्मकः भवति। प्रान्तीयभाषायाः व्याकरणनियमानि संस्कृतभाषायाः पाणिनीयव्याकरणस्य सूत्रावली इव अन्यव्याकरणशास्त्रस्य नियमानि अनुक्रियन्ते। एतया पद्धत्या मौलिकभाषायाः विकृतात्मकभावस्य सृष्टिः भवति। अत्र सम्यक् विकल्प किं भवति भवन्तः वक्तुम् अर्हन्ति। अनुवादपद्धत्याः गुणः न इत्यत्र वदति। एतेषां कः अनुवादपद्धत्याः गुणः नास्ति इति पश्यामः चेत् अत्र समीचीनं विकल्प किं भवति एतया पद्धत्या मौलिकभाषायाः विकृततमभावस्य सृष्टिः भवति। एतत् किं भवति गुणः न भवति एतत् दोषः अस्ति। अनुवादपद्धतिद्वारा यदि वयं पाठयामः मौलिकभाषा विकृतात्मकः भवति अथवा विकृतभावस्य सृष्टिः भवति एतत् अशुद्धं भवति एतत् गुणः नास्ति दुर्गुणः अस्ति एव। अस्तु परवर्ती प्रश्नं प्रति गच्छामः। यथा अनुवादपद्धतिद्वारा पाठयामः तदा कदाचित् संस्कृतभाषायाः व्यवहारे न्यूनता भवति न तु अन्यभाषाणां विकृतात्मकभावस्य सृष्टिः भवति। अतः सम्यक् विकल्पः अत्र किं भवति चतुर्थ विकल्प एव अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। पद्यशिक्षणे प्रधानलक्ष्यं ज्ञानसम्पादनं सृजनात्मके शक्तेः संवर्धनं विविधरीतीनां विवरणम् अथवा रसस्वादनं। पद्यशिक्षणस्य अस्माकं मूललक्ष्यं किम् अस्ति पद्यं वयं पाठयामः चेत् तस्य मूललक्ष्यं किम् अस्ति इति प्रश्नं करोति एव। ज्ञानसम्पादनम् अस्ति अथवा सर्जनात्मकशक्तेः संवर्धनं विविधरीतीनां विवरणम् अथवा रसस्वाद। तत्र सम्यक् विकल्पः किम् अस्ति चतुर्थ विकल्प एव रसस्वादप्राप्तिः एव अस्माकं पद्यशिक्षणस्य प्रधानलक्ष्यं भवति। ज्ञानसम्पादनार्थं भवन्तः साहित्यम् इत्यादि गद्यम् इत्यादि पाठयितुं शक्नुवन्ति एव। सर्जनात्मकशक्तिः इत्युक्ते रचनाकौशल पद्यं पाठयामः चेत् रचनाशक्तेः विकासः न भवति एव। विविधरीतीनाम् अपि ज्ञानं न आगच्छति एव। भिन्नभिन्नरीतिः भवति तेषां रीतीनाम् अपि विषये ज्ञानप्राप्तिः न भवति। अतः सम्यक् विकल्पः किम् अस्ति नाम रसस्वादप्राप्तिः एव अस्माकं पद्यशिक्षणस्य मूललक्ष्यं भवति। व्याकरणशास्त्रस्य अन्य नाम किम् अस्ति कल्पशास्त्रं सांख्यशास्त्रं पाणिनीयशास्त्रं शब्दानुशासनं। व्याकरणशास्त्रस्य अन्य नाम भवति शब्दानुशासनम् अथ शब्दानुशासनम् इत्यत्रापि अमरकोशे उल्लिखितं भवति एव। परवर्ती प्रश्नः अस्ति ऊहाशक्तेः कल्पनाशक्तेः च सम्बन्धनं डेस् शिक्षणस्य उद्देश्यं भवति। ऊहाशक्तिः अथवा कल्पनाशक्ति इत्यादीनां सम्बन्धः केन सह भवति इति प्रश्नं करोति एव। पद्यशिक्षणेन सह गद्यशिक्षणेन सह अथवा व्याकरण अथवा नाटकं। सम्यक् विकल्पः भवन्तः वक्तुं शक्नुवन्ति। कल्पनासम्बन्धी आगच्छति चेत् प्रश्नः भवन्तः निस्सन्देहेन तत्र वक्तुं शक्नुवन्ति पद्यम् इति। पद्ये एव कल्पनाशक्तेः विकासः आगच्छति। तत्र ये रसाः सन्ति ये पदानि सन्ति तेषां भिन्नभिन्न अर्थमपि आगच्छति। अतः ऊहाशक्तिः कल्पनाशक्तेः सम्बन्धनं केन सह भवति पद्यशिक्षणेन सह भवति। परवर्ती प्रश्नः अस्ति वाक्यं रसात्मकं काव्यम् एतत् वाक्यं कस्य भवति।
वाक्यं रसात्मकं काव्यम् एतद् वाक्यं कस्य प्रसिद्धं वाक्यम् अस्ति? जगन्नाथेन विश्वनाथेन मम्मटेन वामनेन। अत्र सम्यक् विकल्पः किम् अस्ति? एतद् वाक्यं मुख्यतः सम्बन्धितः भवति वाक्यं रसात्मकं काव्यं मम्मटेन सह इति। मित्राणि, एतद् अद्यतनसत्रम् आसीत् यत्र वयं चर्चां कृतवन्तः, प्रायः 30 प्रश्नान् आलोचितवन्तः। पुनश्च अग्रिमसत्रे मिलामः, तावत्पर्यन्तं विरमामि। वदतु संस्कृतं, जयतु भारतं, वन्दे मातरम्। धन्यवादः मित्राणि, शुभरात्रि, पुनः श्वः मिलामः।